निशतक्रतो याते जनेषु पञ्चसु इन्द्रतानिदावृणे अनुतेलाय महेन्द्रियाय सत्राधे विश्वमनुवृत्रहत्ये अनुक्षत्रमनुसहव्य शत्रेन्द्रदेवेभिरनुते नृषह्ये आयस्मिन् सप्तवासवास्तिष्ठन्ति स्वारुहो यथा ऋषिर्हदीर्घश्रुतम इन्द्रस्य घर्म अतिथिः आमासु पक्वमैरया सूर्यगोरोहयो दिवि घर्मन्न सामन्तपतातु वृक्तिभिर्जष्टङ्गिर्वनसे गिरः इन्द्रमिद्गाथिनो बृहदिन्द्रमर्केभिरर्किणः इन्द्रम् वाणीरनोषत गायन्ति त्वा गायत्रिणोर्चम् चर्कमर्किणः ब्रह्माणस्त्वा शतक्रत उद्वघोषमिव ये मिरे अगोहोमुजे प्रभरे मामनीषामोधिष्ठदा वन्दे सुमतिम् गृणानाः इदमिन्द्रप्रतिहव्यम् गृभाय सत्याः सन्धु यजमानस्य कामाः विवेशयन्माभिषणा जजानस्तवै पुरा पार्यादिन्द्रमह्नः अरोहसो यत्र पीपरद्यथानो नावे भयान्तमुभये हवन्ते प्रसम्राजम् प्रथममध्वराणामनोहोमुचम् वृषभै यज्ञियानाम् अपान्नपादमश्विना हयन्तमस्मिन्नर इन्द्रियम् धत्तमोजः विन इन्द्रवृधो जहिनी च यच्छवृतन्यतः अधस्पदन्तमीन्द्रधियो अस्मादो अभिलासति इन्द्रक्षत्रमभिवामोजो जायथा वृषभजर्षणीना अपानुभोजनमित्रयन्तमुरम् देवेभ्यो अकृणोर्लोकम् मृगो न भीमः कुचलो गिरिष्ठाः परावता जगामापरस्याः श्रुतदोषदोषाय पविमिन्द्रविक्मम् विशत्रो नाभिविमृधानुदस्व विशत्रो न विमृधानुद विवृत्रस्य हरोरुजा इमन्यमिन्द्रभामितो मित्रस्याभिदासतः त्रातारमिन्द्रमभितारमिन्द्रगो हवे हवे सुहभगोषोरमिन्द्रम् हुवेनुचक्रम् पुरुहूतमिन्द्रग्व स्वस्ति नो मघवधात्मिन्द्रः माते अस्यागो सहसावन्परिष्ठा भगाय भूमहरिवः परादै त्रायस्वनो मृगेभिर्वरोथैस्तव प्रियाः सूरिरस्याम अनवस्ते रथमश्वाय दक्षन्त्वष्टा वज्रम् पुरोदद्युमन्तम् ब्रह्मण इन्द्रम् महयन्तो अर्कैरवर्धयन्न ये हन्तवाहो वृष्णेयत्ते वृषणो अर्कमर्चानिन्द्रग्रावणो अदिभिः सजोषाः अनश्वासो ये पवयो रथा इन्द्रेशिता अभ्यवर्तन् ददस्यून् एतैराजष्टामः प्रजापशुकामो वा पुरस्ताद्दशहोतारमुदञ्चमुपदधाति यावत्पदम् हृदयैयजुषी पत्न्यौ च दक्षिणतः प्राञ्चम् पश्चादुदञ्चम् पञ्चहोतारम्
Uttaratah Pranjanum Shadbhataram Uparishtah Pranjanum Sattahataram Hrdayayajogau Shipatnyashtah Yathavakasham Grahane Yathavakasham Pradigrahan Lokam Pranashtah Sarvasyaita Devata Prita Abhishta Bhavanti Yovaitam Brahmano Veda Amrutena Vrutam Purim Tasmai Brahmaja Brahmaja Ayuh Kirtim Prajam Daduh Shriyah Kandaya Kalyana Nidayethinam Shri Venkata Nivasaya Shri Nivasaya Mangalam ये पुराणमुला ये उत्तवेद कीना श्रीपति दासुलु चढ़रे नडुलु ये पुराणमुला ये उत्तवेद कीना श्रीपति दासुलु चढ़रे Thank you.
ಸಲಂದು ಬೆಳಿಗೆಡಿ
Thank you.
Yeah, no.